श्रीमहाकविकालिदासविरचितः ऋतुसंहारः प्रावृड्वर्णनं नाम द्वितीयः सर्गः अत क्रमप्राप्तं वर्षाकालं वर्णयति सशीकराम्बोदरमत्तकुञ्जरा स्तटित्पताकः अशनिशब्दमर्दलः समागतो राजपदद्युतद्युतिर्गनागमः कामिजनप्रियः प्रिये नितान्तनीलोत्पलपत्रकान्तिभिः क्वचित् प्रभिन्नाञ्चनराशिसन्निभैः क्वचित् सगर्भा प्रमदास्तनप्रभैः समाचितं व्योमगनैः समन्ततः कृशाकुलैश्चातकपक्षिणां कुलैः प्रयाचितास्तोयभरावलम्बिनः प्रयान्ति मन्दं बहुदारवर्षिणो वलाः श्रोत्रमनोहरस्वनाः बलाः सुरेन्द्रचापं ददतस्फटिद्घुनं सुतीक्ष्णधारापतनोऽग्रसायकै स्तुदन्ति चेतः प्रसवं प्रवासिनाम् प्रभिन्नवैधूर्यनिभैस्तृणाङ्कुरैः समाचिता प्रोत्थितकन्दलीदळैः विभाति शुक्लेतररत्नभूषिता वराङ्गणे वा क्षितिरिन्द्रगोपकैः सदा मनोज्ञं स्वनदुत्सवोत्सुकं विकीर्णविस्तीर्णः कलापशोभितं सम्भ्रमालिङ्गनचुम्बनाकुलम् प्रवृत्तनृत्यं कुलमध्यबर्हिणां निपातयन्त्यः परितस्तटध्रुमान् प्रवृद्धवेगैः सलिलैरनिर्मलैः स्त्रियः सुदुष्टा इव जातविभ्रमाः प्रयान्ति सद्यस्त्वरितं पयोनिधिम् तृणोत्करैरुद्गतकोमलाङ्खुरैर्विचित्रणीलैर्हरिणीमुखक्षतैः वनानि वैन्द्यानि हरन्ति मानसं विभूषितान्युद्गतपल्लवैर्द्रुमैः विलोलनेत्रोत्पलशोभिताननैर्मृगैः समन्तादुपजातसाध्वसैः समाचिता सैकतिनीवणस्थली समुत्सुकत्वं प्रकरोति चेतसः अभीक्ष्णमुच्चैर्ध्वणतापयो मुचा गणान्धकारी कृतशर्वरीष्वपि प्रयान्तिरागादभिसारिकाः स्त्रियः पयोधरैर्बीमगभीरणिः स्वनैस्थटिद्भिरुद्वेजितचेतसो वृषं कृतापराधानपि योषितः प्रिया परिष्वजन्ते शयने निरन्तरं विलोचनेन्दवरवारिबिन्दुभिः निषिक्तबिम्भादरचारुपल्लवाः निरस्तमाल्याभरणानुलेपना स्थिता निराशा प्रमदा प्रवासिना विपाण्डुरं कीटरजस्तृणान्वितं भुजङ्गवद्वक्रगतिप्रसर्पितं ससान्द्वसैर्बेकुलैर्निरीक्षितं प्रयाति निम्नाभिमुखं नवोदकम् विपत्रपुष्पां नलिनीं समुत्सुका विहाय भृङ्गा श्रुतिहारिणि स्वनाः पतन्ति मूढाः शिकिनां प्रणृत्यतां कलापचक्रेषु नवोः वनद्विपाणां नववारि दस्वणैः मदान्वितानां ध्वनतां मुहुर्मुहुः कपोलदेशा विमलोत्पलप्रभाः सभृङ्गयूदैर्मदवारिविष्ठिताः सितोत् पल आभाम्बुदचुम्बितो पलाः समाचिताः प्रस्रबनै समन्ततः प्रवृत्तनृत्यै शिखिभिः समाकुला समुत्सुकत्वं जनयन्ति भूधरा कदम्बसर्जार्जुनकेतकीवनं विकम्पयंस्तत्कुसुमादिवासितः शीकराम्भोदरसङ्गशीतलः समीरणः कं न करोति सोत्सुकम् शिरोरुहैः श्रोणितटावलम्बिभिः कुसुमै कुसुमैः सुगन्धिभिः स्तनैः सहारैर्वदनैः ससीदुभिः स्त्रियो रतिं स कामिनाम् प्रतिल्लता शक्रधनुर्विभूषिताः पयोदरास्तोयबरावलं विनः स्त्रियश्च काञ्चीमणिकुण्डलोज्ज्वला हरन्ति चेतो युगत्वत्रवासिनाम् मालाः कदम्बनवकेसरकेतकीभिर् आयोजिता शिरसि बिव्रति योषितोऽध्यः कर्णान्तरेषु ककुभद्रुममञ्जरीभिर् इच्छानुकूलरचिता पुष्पावतं ससुरभिकृतकेशपाशा श्रुत्वा ध्वनिं जलमुचां त्वरितं प्रदोषे शय्यागृहं गुरुगृहात् गुरु गुरु प्रविशन्ति नार्यः कुवलयदलनीलैरुन्नतैः स्तोयनं रैः मृदुपवनविदूतैः मन्दमन्दं चलद्भिः अपहृतमिव चेतस्तो यदैस्येन्द्रचापै पथिकजनवधूनां तद्वियोगकुलानाम् मुदित इव कदम्बैर्जातपुष्पैः पवनचलितशाकैः शाकिभिर्न्युत्यतीव हसितमिव केतकीनाम् नवसलिलविषेकाच्चान्ततापोवणान्तः शिरशिवकुलमालां मालतीभिस्समेतां विकसितनवपुष्पैर्योदिकाकुड्मलैश्च विकचनवकदम्बैः कर्णपूरं वधूनां रचयति जलदौगः कान्तवत्काल ददति वरकुचाग्रैरुन्नतैर्हारयष्टिं रतनुसीतदुकूलान्यायतैः श्रोणिभिं भैः नवजलकणसेकादुद्गतां रोमराजिं ललितवलिविभङ्गैर्मध्यदेशैश्च नार्यः नवजलकणसङ्गात् शीततामादधानः कुसुमबरनकानां लासकः पादपानां जणितरुचिरगन्धः केतकीनां रजोभिः हरिहरति नभस्वान् प्रोषितानां मणांसि जलबरविनतानामाश्रयो अस्माकमुच्चैः रयमिति जलसेकैः स्तो यदा स्तोय अतिशयपरुषाभिर्ग्रीष्मवह्ने शिखाभिः समुपजनिततापं ह्लादयन्तीव विन्ध्यम् बहुगुणरमणीयः कामिनी चित्तःहारी तरुविटपलतानां बान्धवो निर्विकारः बलदसमय प्राणिनां प्राणभूतो दिशतु तव हितानि प्रायशो वाञ्छितानि